सर्वस्वरूप सर्वेश सर्वशक्ति समन्वित सर्वपालक सर्वेश प्रसिद्ध परमेश्वर। गुड मॉर्निंग, सुप्रभात, नमो नमः। मैं तहे दिल से आप सभी को संस्कृत दिवस की हार्दिक शुभकामनाएं देती हूँ। आप सभी जानते हैं कि प्रतिवर्ष राखी पूर्णिमा के दिन हम संस्कृत दिवस मनाते हैं। आप क्या इसका कारण जानते हो? नहीं तो चलिए मेरे साथ प्राचीन काल की तरफ चलते हैं। प्राचीन भारत देश में श्रावणी पूर्णिमा के दिन अध्ययन का प्रारंभ किया जाता था, अर्थात शिक्षण सत्र इसी श्रावणी पूर्णिमा से शुरू होता था और शिक्षा का प्रमुख स्रोत थे ऋषि। इसीलिए इसी श्रावणी पूर्णिमा के दिन अर्थात राखी पूर्णिमा के दिन ऋषि पर्व तथा संस्कृत दिवस मनाने का प्रघात है। संस्कृत भाषा हमारे पूर्वजों की धरोहर है और इसीलिए इस भाषा का प्रचार करना, प्रसार करना यह हमारा नैतिक कर्तव्य है। आप सभी जानते हैं कि आज सभी और अंधाधुंधी मची हुई है, संस्कारों की कमी हो रही है, दुर्व्यवहार दुराचार यह बढ़ता ही जा रहा है। अगर हमें इन सभी बातों को नियंत्रित करना हो तो हमें संस्कृत भाषा तथा अपने ग्रंथों में दिए हुए सुवचनों को पढ़ना होगा, उसका अभ्यास करना होगा और उसे प्रतिदिन अपनाना होगा। संस्कृत के सुवचन सारगर्भित है, छोटे छोटे पंक्तियों में बड़े बड़े अर्थ बताए जाते हैं और आज अगर हमें अपने बच्चों पर संस्कार करने हो, उन्हें संस्कारित बनाना हो तो संस्कारित तथा परिष्कृत ऐसी इस संस्कृत भाषा का हमें आधार लेना ही पड़ेगा, उसे सीखना ही पड़ेगा। यह अपने समय की ज़रूरत है। हमारे बच्चों को संस्कृत भाषा का महत्व समझाने का हमने बेड़ा उठाया है और इसीलिए प्रतिवर्ष हम हमारे विद्यालय में संस्कृत दिवस का आयोजन बड़े जोश से करते हैं। आओ देखते हैं हमारे बच्चे क्या प्रस्तुत कर रहे हैं। नमो नमः। वयम् भारतीयः। अस्माकं कोऽपि कार्यक्रमः भवतु, कार्यक्रमस्य प्रारम्भः ईश्वरवन्दनया सरस्वतीवन्दनया एव भवति। अद्य कार्यक्रमस्य प्रारम्भः अपि सरस्वतीवन्दनया एव भवति। अस्माकं विद्यालयस्य एका छात्रा महेक्षः इदानीं सरस्वतीवन्दनां करोति। चलतु पश्यामः। शोभना सरस्वती वंदना। क्षणशः कणशश्चैव विद्यामर्थं च साधयेत्। क्षणशः कणशश्चैव विद्यामर्थं च साधयेत्। क्षणत्यागे कुतो विद्या, कणत्यागे कुतो धनम्। अर्थात जीवन में हर पल का उपयोग करते हुए हमें ज्ञान प्राप्त करना चाहिए और कण कण से धन जोड़ना चाहिए। अगर हमने क्षण व्यर्थ गवा दिए तो ज्ञान कैसे मिलेगा और कण व्यर्थ गवा दिए तो धन का संचय कैसे होगा। तथा च दुर्जनः परिहर्तव्यः विद्यालङ्कृतोऽपि सन्। दुर्जनः परिहर्तव्यः विद्यालङ्कृतोऽपि सन्, मणिना भूषितः सर्पः किमसौ न भयंकरः। अर्थात दुर्जन व्यक्ति कितना भी पढ़ा लिखा क्यों न हो, उसका हमें त्याग ही करना चाहिए।
क्या रत्न से विभूषित सांप भयंकर नहीं होता? अर्थात होता है, इसलिए दुर्जन व्यक्ति से हमेशा दूर रहना चाहिए। इस तरह के कई संस्कृत श्लोक हैं जो हमें जीवन जीने की कला सिखाते हैं। सैकड़ों साल पहले लिखे गए ये श्लोक आज भी उतने ही उपयोगी हैं। आगच्छन्तु अधुना वयम् अस्याः संस्कृतभाषायाः महत्वं तथा कानिचित् तथ्यानि शृणुमः। सर्वेभ्यो नमो नमः। यावत् भारतवर्षं स्यात् यावत् विन्दे हिमाचलौ यावत् गंगा च गोदा च तावदेव हि संस्कृतम्। संस्कृतं नाम भाषाणां जननी। जगति 97% भाषाः संस्कृतात् विकसिताः, यथा हिंदी, मराठी, बेंगोली इत्यादि। सर्वाणि शास्त्राणि संस्कृतभाषायां विकसितानि सन्ति, यथा AM तथा च PM। एतयोः कालसूचकयोः मूलं भारते एव आसीत्, किन्तु केनचित् पाश्चिमात्येन उक्तं AM इति आंटी मेरिडियम एव PM इति पोस्ट मेरिडियम। आंटी नाम आद्यं, किन्तु कस्य आद्यं? PM इति पोस्ट मेरिडियम। पोस्ट नाम अनन्तरं, किन्तु कस्य अनन्तरं? एतत् केनापि न स्पष्टीकृतम्। अस्माकं संस्कृतभाषानुसारं AM इति आरोहणमार्तण्डस्य, PM इति पतनमार्तण्डस्य। मार्तण्डम् इति सूर्यः। नासा वैज्ञानिकः उक्तवान् अमेरिकादेशः 6th तथा 7th जनरेशन् कृते संस्कृतसङ्गणकस्य निर्माणं करिष्यति। अनेन सङ्गणकः तस्य उच्चतमसीमा पारयिष्यति। संस्कृते वाक्येषु शब्दानां क्रमः आवश्यकं नास्ति। एकदा नासा वैज्ञानिकः अंतरिक्षे भ्रमणं करोति। सः मित्रं संदेशं प्रेषयितुम् इच्छति। तस्य संदेशः मित्रं प्रति सम्यक् क्रमेण न गच्छति। सः नैकानां भाषाणां प्रयोगः करोति, परन्तु तस्य प्रयोगः निष्फलः। अन्ते सः संस्कृते संदेशः प्रेषयति। तदा संदेशः योग्यप्रकारेण गच्छति। भाषा यदि रक्षणीया तर्हि तस्य प्रयोगः कर्तव्यः। अतः प्रत्येक मुखे भाषा भवेत्। भाषायाः पठन पाठनेन एव तत्र अभिवृद्धिः संजायते। आगच्छन्तु संस्कृत दिने संस्कृत अध्ययनस्य, संस्कृत प्रचारस्य च दृढ संकल्पं कुर्मः। भारतं संस्कृत माध्यमेन विश्वगुरु पदं प्रापयामः। एवं च अन्ते एतावत् एव वदामि। सुरस सुबोधा विश्वमनोज्ञा ललितरत्यारमणीया भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। अर्थात भारत की दो प्रतिष्ठाएं, दो सम्मानजनक बातें हैं, एक संस्कृत भाषा और एक भारत की संस्कृति। अस्माकं समग्रमपि साहित्यं संस्कृतं भाषायाम् एव वर्तते, यथा वेदाः, पुराणानि, उपनिषदः, रामायणं, महाभारतं, दर्शनग्रन्थाः सर्वेपि संस्कृतभाषायाम् एव रचितम् अस्ति। तथा च गणितशास्त्रं, ज्योतिषशास्त्रं, राजनीतिशास्त्रं, तत्त्वज्ञानम् अपि अस्यां भाषायाम् एव निबद्धम् अस्ति। यतः प्राचीनकाले संस्कृतभाषा एव व्यवहारस्य भाषा आसीत्। आगच्छन्तु अधुना वयम् अस्याः भाषायाः केषाञ्चित् विदुषां विषये जानीमः। नमो नमः। अहं ब्राह्मी श्रीधर अस्मि। अहं आचार्य चाणक्यस्य विषये वदामि। आचार्य चाणक्यस्य नाम विष्णुगुप्तः आसीत्। सः कौटिल्यः अपि कथयति। आचार्य चाणक्यः अतीव बुद्धिमान् आसीत्। चन्द्रगुप्तमौर्यस्य सः गुरुः आसीत्। आचार्य चाणक्येन स्वशिष्यं चन्द्रगुप्तं राज्यपदम् आरूढं कृतवान्, परन्तु सः स्वयं निर्लोभी आसीत्। तेन कदापि धनस्य उपयोगः स्वकार्याय न कृतः। चाणक्यनीतिः तथा कौटिल्य अर्थशास्त्रम् इत्यादि तस्य प्रसिद्धाः रचनाः सन्ति। अद्यपि तस्य उपदेशानां पालनं शासनकर्तारः कुर्वन्ति। धन्यवादः। नमो नमः। अहं ऋषिकेश नायरः अस्मि। अहं महर्षि व्यासस्य विषये कथयामि। को न जानाति महाभारतस्य नाम? अस्माभिः दूरदर्शने महाभारतम् इति मालिका अपि दृष्टा। महर्षि व्यासेन इदं महाभारतं लिखितम्। महाभारते कौरव पांडवानां
च कथा अस्ति। श्रीमद् भगवद्गीता अपि महाभारतस्य एकः अंशः अस्ति। महाभारते 111,000 श्लोकाः सन्ति। महाभारतं पञ्चमवेदः इति अपि कथ्यते। तथा महर्षि वाल्मीकिः वेदव्यासः इति नामना अपि प्रसिद्धम् अस्ति। महाभारत के विषय में कहा जाता है, यदि हास्ति तदन्यत्र यन्नेन हास्ति न तत् कुत्रचित्। अर्थात धर्म, कर्म, अर्थ और मोक्ष, इन सभी पुरुषार्थों के बारे में जो बातें महाभारत में है वो तो अन्यत्र कहीं भी मिल सकती है, पर जो बातें यहाँ नहीं है वह अन्यत्र कहीं भी नहीं है। धन्यवाद। नमो नमः। पंडिता रमाबाई महति समाज सेविका आसीत्। पंडिता रमाबाई संस्कृत भाषायां वेद शास्त्रे अपि निपुणा आसीत्। सा देश विदेशानां अनेकासु भाषासु निपुणा आसीत्। सा लेखिका अपि आसीत्। पुणे नगरे मुक्ति मिशन नाम संस्था अस्थापयत्। तस्याः संस्था अद्यापि प्रचलति। धन्यवादः। नमो नमः। मम नाम सोहम गुंजाल अस्ति। अहम् महाकवि कालिदासस्य विषये कथयामि। संस्कृत भाषायाः पञ्च महाकवयः सन्ति। कालिदासस्य स्थानम् अग्रगण्यम् अस्ति। कालिदासस्य रचनाः सम्पूर्ण विश्वे प्रसिद्धाः सन्ति, यथा अभिज्ञानशाकुन्तलम्, मेघदूतम्, विक्रमोर्यवर्ष्यम् इत्यादि। प्रसिद्धं मेघदूतम् इति महाकाव्यं कालिदासेन नागपुर नगरस्य समीपे रामटेक इति ग्रामे स्थित्वा लिखितम् इति मन्यते। अतः तत्र कालिदासस्य स्मारकम् अपि अस्ति। नमः महाकाव्ये कालिदासाय। नमो नमः। मम नाम आदित्य खड्से अस्ति। अहं रामायणस्य विषये कथयामि। रामायणम् अस्माकं सर्वेषां भारतीयानां प्रियः विषयः। भवन्तः सर्वे जानन्ति एव यत् रामायणं महाकाव्यस्य रचयिता महर्षि वाल्मीकिः अस्ति। रामायणम् आदिकाव्यम् अस्ति तथा महर्षि वाल्मीकिः आदिकविः कथ्यते। वाल्मीकिः ऋषिः पूर्वं दस्युः आसीत्। तस्य नाम रत्नाकर इति आसीत्। नारदमुनेः उपदेशेन सह तपस्याम् अकरोत्। महर्षि वाल्मीकिः च अभवत्। रामायणम् अस्माकं धर्मग्रन्थः अस्ति। अस्मिन् 24,000 श्लोकाः सन्ति। यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावत् रामायणी कथा लोकेषु प्रचरिष्यति। अर्थात् जब तक इस धरती पर पर्वत और नदी है तब तक रामायण की कथा प्रसिद्ध रहेगी। जयतु श्री रामः। जयतु भारत। धन्यवाद। नमो नमः। आर्यभट्टस्य जन्म पाटलिपुत्र नाम नगरे अभवत्। आर्यभट्टः शून्यस्य आविष्कर्ता। सः महान् गणितज्ञ, ज्योतिषशास्त्रज्ञ आसीत्। सूर्यग्रहणं चन्द्रग्रहणं कथं भवति अस्मिन् विषये सः सर्वप्रथम प्रतिपादितम्। अस्मादेव कारणाय अस्माकं प्रथमोपग्रहस्य नाम आर्यभट्टः इति कृतम्। नमो नमः। संस्कृत भाषायाः गौरवार्थं तथा तस्य अपकीर्ति दूरीकरणार्थे कविना विरचितं एकं प्रसिद्धं गीतं छात्रः प्रस्तोष्यति। संस्कृत भाषा भारताय विश्वगुरुः इति ख्याति। अददात् ददाति दास्यति। अतः वैदिक वाङ्मयं साहित्यं तथा अर्वाचीन काव्यानि अपि सुलभ सरल भाषायां सन्ति इति कवेः मतम्। अतः वयं कर्णमधुरं ज्ञानप्रचुरं गीतं शृण्मः। गीतस्य शब्दाः सन्ति अमृतवाणी संस्कृतभाषा, नैव क्लिष्टा न च कठिना। रमणीया सुरस सुबोधा विश्वमनोज्ञा ललिता रमणीया अमृतवाणी।
शोभनम्, बहु शोभनम्। अधुना सर्वत्र कोरोना इति महारोगः प्रचलति। सर्वे जनाः स्वास्थ्यस्य कृते चिन्ताकुलाः सन्ति। इदानीं वयं पश्यामः एका शाकविक्रेती स्वास्थ्यवर्धनाय किं किं कथयति। चलतु शृण्मः। शाकं क्रीणातु। नमो नमः। अहं शाकविक्रेती वाग्मि। अहं प्रतिदिनं शाकानि विक्रेतुं यत्र तत्र गच्छामि। मम समीपे कानि शाकानि सन्ति पश्यतु। आलुकं, कटोलं, पलाण्डु, कर्कटं, मरीचिका। स्वास्थ्यवर्धकानि फलानि अपि सन्ति। मम समीपे फलानि अपि सन्ति कदलीफलं, दाटिमं, सेवफलं। फलानि शाकानि खादित्वा जनाः शक्तिमन्तः भवति। शुभं भवतु। उत्तमः, अति उत्तमः प्रस्तुतीकरणम्। नमो नमः। सर्वेषां संस्कृतदिनस्य शुभाशयाः। छात्राः, प्रातः उत्थाय वयं विविधानि कार्याणि कुर्मः। तेषां प्रारम्भः श्लोकैः भवति। यथा प्रातः उत्थाय वयं श्लोकं वदामः, भोजनकाले वयं श्लोकं वदामः। एतेषां सर्वेषां प्रस्तुतिकरणम् अधुना अस्माकं मोडर्न् विद्यालयस्य छात्राः कुर्वन्ति। शृण्वन्तु सर्वे। छात्रो, संस्कृत से वाणी की सुलभता हम कैसे प्राप्त कर सकते हैं, इसका एक उदाहरण भी अभी एक छात्र द्वारा अभी हम देखेंगे। विद्यालय पठनं भवति। विद्यादत्त
धन्यवाद छात्राः, अति उत्तमः प्रयासः। इदं संसारं परिवर्तनशीलः अस्ति। अस्मिन् परिवर्तनशील संसारे निरन्तरं विज्ञानस्य अपि परिवर्तनं प्रगतिः भवति एव। एकस्मिन् क्षणे एव वयं विश्वस्य सर्वाणि विषयाणि सर्वाणि कार्याणि कर्तुं पारयामः। अन्तर्जालम् एतत् पदम् अर्थात् किम्? इंटरनेट एतत्तु अस्माकं जीवनस्य अविभाज्यम् अंगमेव। अन्तर्जालम् अर्थात् इंटरनेट, तस्य प्रयोगेन विना वयम् अस्मिन् काले किमपि कर्तुं न शक्नुमः। तथैव डिजिटल इंडिया, एषा परिभाषा, एषा संकल्पना अधुना सर्वप्रथिता अस्ति। अधुना अस्माकं विद्यालयस्य दशमकक्षायाः छात्राः जय जेठवानी, अर्णव कुमार तथा नयन झनवर पीपीटी द्वारा अस्मान् विज्ञानस्य प्रगतिं दर्शयन्ति। पश्यतु। डिजि भारतम्। अद्य संपूर्ण विश्वे डिजिटल इंडिया इत्यस्य चर्चा श्रूयते। अस्य पदस्य क भावः इति मनसि जिज्ञासा उत्पद्यते। कालपरिवर्तनेन सह मानवस्य आवश्यकतया अपि परिवर्तते। प्राचीनकाले ज्ञानस्य आदानप्रदानं मौखिकम् आसीत्, विद्या च श्रुतिपरम्परया गृह्यते स्म। अनन्तरं तालपत्रोपरि भोजपत्रोपरि च लेखनकार्यम् आरब्धम्। परिवर्तिनिकाले कर्गदस्य लेखनयः च आविष्कारेण सर्वेषामेव मनोगतानां भावानां कर्गोदोपरि लेखनं प्राप्तम्। टङ्कणयन्त्रस्य आविष्कारेण तु लिखिता सामग्री टङ्कणीता सति बहुकालाय सुरक्षिता अटिष्ठ। वैज्ञानिकप्रविधेः प्रगतियात्रा पुनरपि अग्रे गता। अद्य सर्वाणि कार्याणि सङ्कणकनामकेन यन्त्रेण साधितानि भवन्ति। समाचारपत्राणि, पुस्तकानि च कम्प्यूटर् माध्यमेन पठ्यन्ते, लिख्यन्ते च। कर्गद्योगे वृक्षाणाम् उपयोगेन वृक्षाः क्रयन्ते स्म। परं सङ्कणकस्य अधिकाधिक प्रयोगेण वृक्षाणां कर्तने न्यूनता भविष्यति इति विश्वासः। अनेन पर्यावरण सुरक्षायाः दिशि महान् उपकारो भविष्यति। अधुना आपणे वस्तुक्रयार्थं रूप्यकाणाम् अनिवार्यता नास्ति। डेबिट कार्ड, क्रेडिट कार्ड इत्यादयः सर्वत्र रूप्यकाणां स्थानं गृहीतवन्तः। वित्तकोषस्य, बैंकस्य चापि सर्वाणि कार्याणि सङ्कणकयन्त्रेण सम्पाद्यन्ते। बहुविधाः अनुप्रयोगाः ऐप मुद्राहीनाय, विनिमयाय, कैशलेस ट्रांजेक्शन सहायकाः सन्ति।
कुत्रापि यात्रा करणीया भवेत् रेलयान यात्रापत्रस्य वायुयान यात्रापत्रस्य अनिवार्यता अद्य नास्ति। सर्वाणि पत्राणि अस्माकं चलदूरभाषायन्त्रे ईमेल इति स्थाने सुरक्षितानि भवन्ति, यानि सन्दर्श वयं सौकर्याणं यात्राः आनन्दं गृहीमः। चिकित्सालयेपि उपचारार्थ रूप्यकाणाम् आवश्यकताद्य नानुभूयते। सर्वत्र कार्ड माध्यमेन ई बैंक माध्यमेन शुल्कं प्रदातुं शक्यते। तदिनं नाति दूरं यदा वयं हस्ते एकमात्रं चलदूरभाषायन्त्रम् आदाय सर्वाणि कार्याणि साधयितुं समर्था भविष्यामः। वस्त्रपुटके रूप्यकाणाम् आवश्यकता न भविष्यति। पासबुक चेकबुक इत्यनयोः आवश्यकता न भविष्यति। पठनात् पुस्तकानां समाचारपत्राणाम् अनिवार्यता समाप्तप्रायः भविष्यति। लेखनार्थम् अभ्यासपुस्तिकायाः कर्गदस्य वा नूतनज्ञानान्वेषणार्थः शब्दकोशस्यापि आवश्यकता न भविष्यति। अपरिचित मार्गस्य ज्ञानार्थं मार्गदर्शकस्य मानचित्रस्य आवश्यकतायाः अनुभूतिः अपि न भविष्यति। एतत् सर्व एकेनैव यन्त्रेण कर्तुं शक्यते। शकादिक्रयार्थं फलक्रयार्थं विश्रामगृहेषु कक्षं सुनिश्चित कर्तुं चिकित्सालय शुल्कं प्रदातुं विद्यालय महाविद्यालय चापि शुल्कं प्रदातुं किं बहुना दानमपि दातुं चलदूरभाषायन्त्रमेव अलं डिजिभारतम् इति अस्याः दिशि वयं भारतीयाः द्रुतगत्याः अग्रेसरामः। बहु शोभनं छात्राः, बहु शोभनं छात्राः। वदन्तु अहं का अस्मि? समीचीनम्, अहम् अध्यापिका अस्मि। एवमेव वयम् अस्मान् अभितः अनेकान् व्यवसायिनः पश्यामः, यथा चिकित्सकः, अभियन्ता, समाजसेविका। चलतु चलतु, अधुना ते किं कुर्वन्ति, किं वदन्ति शृण्वन्तु सर्वे। नमस्कारम्। अद्य शिक्षणक्षेत्रे भवः जनाः बालाः अभियन्तापदेन आकर्षिता। अस्य अनेकाः शाखाः भवन्ति, यथा सङ्गणक अभियन्ता, विद्युत अभियन्ता, यान्त्रिक अभियन्ता, मैन् अभियन्ता, रासायनिक अभियन्ता इत्यादयस्य मार्गस्य निर्मितितः गृहनिर्माणपर्यन्तं सर्वयन्त्राः कारयितुम् अभियन्तारः कार्यरताः भवन्ति। अहम् अपि सङ्गणक अभियन्ता अर्थात् कम्प्यूटर् इञ्जिनियर् भवितुम् इच्छामि। धन्यवादम्। अहं समाजसेविका अस्मि। समाजे दीनान् पीडितान् च सहकार्य अस्माकम् आद्यकर्तत्वम् अस्ति। समाजपरिवर्तनाय, प्रबोधनाय वयं सततं प्रयत्नं कुर्मः। ग्रामं ग्रामं गत्वा जनजागृतिप्रयासः कुर्मः। पीडितजनान् साहाय्यं कृत्वा तेषाम् अपत्यानां कृते अन्नं, वस्त्राणि, शिक्षणम् आदिना प्रबन्ध कुर्म। यत्र कुत्र भवति समस्या, गच्छति तत्र समाजसेविका। धन्यवाद। अहं शिक्षिका अस्मि। शिक्षिकाः समाज प्रबोधकाः भवन्ति। शिक्षिकस्य व्यवसाय सर्वान् व्यवसायान् शिक्षयति। शिक्षणक्षेत्रे महिला शिक्षिकानां योगदानं स्पृहणीयम् अस्ति। सर्वे शिक्षक शिक्षिकाः परिवर्तनशीलकालेन सह परिवर्तयन्ति। नूतन कार्यपद्धतः अवलम्बनं कालेन सह परिवर्तयन्ति। अधुना तु सङ्गणक दूरभाषेणेत्र एव विद्यानास्य कुर्वन्ति महिलाभिः। एतत् अधिकारं येन दत्तं तं फुले अहं शतशः नमामि। अहम् चिकित्सकः अस्मि। मम समीपे पीडिताः जनाः रोदन्तः आगच्छन्ति, परन्तु गमनसमये हसन्तः ते अस्मान् प्रहसन्ति।
कोरोना काले तु वयं श्रद्धा प्रश्न विस्मृत्य आत्मानं परिवारः च दुलस्य समर्पण भावेन रक्षः कुर्मः। अतः अस्मानं जनाः कोरोना वॉरियर्स इति कथयन्ति। धन्यवादः। अहम् आपणः अस्मि, एतत् मम आपणम्। मम आपणे अनेकानि वस्त्राणि सन्ति। मम शाटिका नाम आपणः। सुन्दराः, आकर्षकाः, विभिन्नरङ्गाः शाटिकाः महिलानां मनसां हरन्ति। महिलानाम् एतत् सर्वश्रेष्ठ आभूषणम् एव। आगच्छतु, आगच्छतु, पश्यतु, क्रीणातु। एषा शाटिका, एषा शाटिका। धन्यवादः। साहित्य संगीतकला परमानंद साधकम्। नृत्यम्। नृत्यम् तु मानवानाम् अभिव्यक्तीनाम् एकं रसमयं प्रदर्शनम् अस्ति। नृत्यकला सार्वभौमिका अस्ति। तस्य कृते स्थानस्य किमपि न बन्धनम् अस्ति। जन्मतः एव रुदन् शिशुः हस्तपादादिकाः क्रियाः करोति स्म। तेन एव नृत्यस्य आङ्गिक प्रकारः निर्मितः एवम् अहं मन्ये। अधुना दशमकक्षायाः कन्या छात्राः नृत्यं प्रदर्शितुम् आगच्छन्ति। गीतस्य शब्दाः सन्ति, कल्ले बुध्यति मम जननी। इट् मीन्स् मै मदर् वेक्स् अप् इन् द मार्निङ्ग् एण्ड् शी अवेकन्स् मी।
वयं कार्यक्रमस्य अन्तिमे चरणे आगच्छामः। सर्वाभिः संस्कृत अध्यापिकाभिः सह अहं सर्वेभ्यः धन्यवादान् दातुम् इच्छामि। अस्माकं विद्यालयस्य संचालिका माननीया निरुकपाई महोदया, प्राचार्या रूपाली डे महोदया तथा व्यवस्थापकः रोहन कपाई महोदयः, एतेषां वयं ऋणाङ्किताः स्मः। एतेषां सहायतां विना, प्रेरणया विना अयं कार्यक्रमः संभवः न भवेत्। धन्यवादाः मान्यवराः। सर्वान् छात्रान्, तेषां मातापितरौ च धन्यवादाः, ये अस्मिन् कार्यक्रमे सहभागिनः सन्ति। अस्माकं विद्यालयस्य कलाविभागः, नृत्यविभागः तथा तकनीकी सहायकः रेमण महोदयाय विशेषरूपेण धन्यवादः। तस्य सहायतां विना अयम् आभासी कार्यक्रमः संभवः न भवेत्। अन्ते अहं सर्वेभ्यः दर्शकेभ्यः धन्यवादान् दातुम् इच्छामि। धन्यवादः सर्वेषां। जयतु भारतं, जयतु संस्कृतं, जयतु संस्कृतं, जयतु भारतम्।